हरि ओं नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य चतुर्थं दिनम्। अग्रिमश्लोकः पाराशर्यवचसरोजममलं गीतार्थगन्धोत्कटं नानाख्यनककेसरं हरिकथा सम्बोधनाबोधितं लोके सज्जनषट्पदैरहरः पेपीयमानं मुदा भूयात् भारतपङ्कजं कलिमल प्रध्वंसि न श्रेयसे। अस्तु, अस्मिन् श्लोके सम्पूर्णमहाभारतस्य वर्णनं भवति। अत्र महाभारतम् अत्र उपमेयं भवति। एतत्तु सरोजेन उपमीयते। अत्र सरोजम् अथवा पङ्कजम् यदस्ति तत् अत्र उपमानं भवति। महाभारतम् इत्येतत् उपमेयं भवति अत्र। अस्तु, इदानीं भारतपङ्कजं भूयात्। सो अत्र भारतपङ्कजं, भारतमेव पङ्कजम् इति कर्मधारयः। So the Bharatam itself is compared as a pankajam, it's a Padma Pushpa. So Bharata Pankajam Bhuyat, let Bharata Pankajam be there. How? Shreyase. Shreyo Nimittam etat Bharata Pankaja Pushpam Bhavatu iti atra Vishayah. Kasya Shreyaha Anena Pushpena Bhavatu Naha Shreyaha. So Naha is the Asmakam इत्यस्य पुनः पर्यायशब्दः विभक्तिपाठं पश्यामः चेत् ज्ञायते। अत्र अस्माकं श्रेयसे भारतपङ्कजं भूयात्. So that the भारतपङ्कजं be there for our goodness or wellness. So तथा अर्थः भवति। अस्तु, इदानीम् अत्र भारतपङ्कजशब्दस्य अन्यानि कानिचन विशेषणपदानि भवन्ति। अत्र कथं पाराशर्यवचः, सरोजम्, अमलं, गीतार्थगन्धोत्कटम्, अनन्तरं नानाख्यनककेसरं, हरिकथासम्बोधनाबोधितं, पुनः पेपीयमानम्। एतानि सर्वाणि अपि भारतपङ्कजशब्दस्य विशेषणानि। पुनः तत्र लोके सज्जनषट्पदैः अहरहः मुद, एतानि तत्र पेपीयमानशब्देन अन्वयं प्राप्नुवन्ति. So I hope you are able to understand it clear. So all these are visheshanams for Bharata Pankajam, and these four, Loke, Sajjana Shatpadehi, Aharaha, Muda. So these four gives Anvaya with Pepiyamana. Idanim Kramashah Arambha Kurmaha. So Parasharya Vachaha. Astu Parasharyasya Apatyam Puman Parasharyaha Yai iti तदितान्तप्रत्ययः तत्र भवति। अत्र व्यासः एव अत्र पाराशर्यः भवति। अत्र पराशरः, पराशरस्य पत्यं पुमान् पाराशर्यः। पुनः पाराशर्य वचः, पुनः तत्र पाराशर्यस्य वचः इति तत्पुरुषसमासः, तत् षष्ठी तत्पुरुषसमासः, द वर्ड्स् आफ् द व्यास, अतः पाराशर्य वचः। पुनः वचस् इति शब्दः नपुंसकलिङ्गशब्दः, सकारान्तशब्दः, अतः वचः इत्येतत्तु पाराशर्यवचः इत्येतत् तत्पुरुषसमासे विद्यते। पुनः नपुंसकलिङ्गशब्दः, एतत्तु भारतपङ्कजशब्दस्य विशेषणं भवति। अनन्तरम् अत्र पाराशर्यवचः इत्यनेन व्यासेन प्रोक्तम् इत्येव तत्र अर्थः भवति। परन्तु लेखनं तु गणेशेन कृतं, परन्तु व्यासेन प्रोक्तं, वचोभिः प्रोक्तम् इति तत्र वचः, वचशब्दः तत्र भवति। अतः पाराशर्यवचः भारतपङ्कजम्। अग्रे सरोजं, सरसि जायते इति सरोजं। समीचीनम्। अनन्तरं सरोजम्, अनन्तरम् अमलम् इत्यस्य विवरणं। तत्र कः समासः? नै तत्पुरुषसमासः। नै बहुव्रीहि समासः भवति। ओके, पङ्कजं अतः नै, आम् आम् आम्, मलप्रधानः नै बहुव्रीहि। अस्तु अस्तु। अग्रे गीतार्थगन्धोत्कटम्,
गन्धः गीतायाः अर्थः गीतार्थः षष्ठीतत्पुरुषः पुनः गीतार्थः एव गन्धः इति कर्मधारयः अस्तु गीतार्थगन्धः अत्र उत्कट मीन्स् अधिकम् अस्ति इति अर्थः अतः गीतार्थगन्धः उत्कटः यस्य तत् यस्मिन् यस्मिन् तद् गीतार्थ गन्धोत्कटम् उत्कटम् ओके So one would has गीतायाः more gandha or flavor of Gita-artha, and that is called Gita-artha Gandhotkata. अत्र गीतार्थ गन्धोत्कटम् इति बहुव्रीहि पुनः तत्र गीतार्थः तत्पुरुष गीतार्थ गन्धः पुनः तत्पुरुषः अन्ते बहुव्रीहि भवति नानाख्यानक केसर ओके अत्र नाना आख्यानक केसर so kesara is that strings and आख्यानक means the kathaः लघुकथाः लघुकथा आख्यानकम् इति उच्यते विग्रहः द्विधा भवितुम् अर्हति प्रथमं नाना आख्यानकानि so there are many लघु stories so नाना आख्यानकानि केसराणि यस्य तत् नानाख्यानक केसरम् इति भवति बट परन्तु अत्र द्वितीया एव खलु अत्र द्वितीया न प्रथमा भवति सर्वत्र प्रथमा एव प्रथमा एव वा अत्र भारतपङ्कजशब्दस्य विशेषणं भारतपङ्कजं भूयात् भारतपङ्कजं कर्तृत्वेन प्रयुक्तं तत्र तस्य विशेषणमपि कर्तृत्वेन भवति अतः प्रथमा अतः नाना आख्यानकानि केसराणि यस्य तद् नानाख्यानक केसरम् अन्यथा कथं भवति आख्यानकानि केसराणि आख्यानक केसराणि नाना आख्यानक केसराणि यस्य तद् नानाख्यानक केसरम् yeah there are two ways you can split it so it means the flower has the filaments the filament as a filaments the filaments are nothing but there's lagu stories that we see in the Mahabharata and there are many such filaments many such stories are there in that pushpam that's why it's called Nanakyanaka Kesara so next one Harikatha Sambodhana Bodhitam Harikatha Sambodhana Abodhitam Sambodhanam nama Upadeshah iti artha पुनः आबोधितं नाम प्रकाशितम् इति अर्थः so now we can make samasa vigraha vakya so arehe katha harikatha the story of harikatha अत्र हरिकथा च संबोधनं च एवं विग्रहः भवितुमर्हति हरिकथा संबोधने अथवा संबोधनम् इति समाहारत्वन्ते तथा अग्रे हरिकथा एव संबोधनं तथापि विग्रहः भवितुमर्हति प्रथमस्यैव प्रधानता भवति वस्तुतः हरिकथा संबोधनाभ्याम् आबोधितं पुष्पं भारतपङ्कजम् अग्रे so the meaning is the Bharatapankajam the Mahabharatam is expressed with a lot of upadeshas and also the story of Hari that's what it actually means so Harikatha Sambodhana Bodhitam अस्तु इदानीम् अग्रे पेपीयमानम् अस्तु अत्र पेपीयमानम् इत्येतत् भारतपङ्कजशब्दस्य विशेषणं भवति अत्र पा धातोः अत्र यङन्तरूपम् इति उच्यते यङ् इति कश्चन प्रत्ययः भवति यथा निच् भवति तथा यङ् प्रत्ययः धातोः भवति पा धातोः यङ् प्रत्यये कृते पेपीय इति रूपं भवति तन्नाम अर्थः पुनः पुनः पिबति इत्यस्मिन् अर्थे भवति उदाहरणं बोभूयते इति वदामः चेत् पुनः पुनः भवति इति अर्थः उदाहरणं वृष्टिर्भूयते नाम वृष्टिः पुनः पुनः भवति इति अर्थः सो अधिकम् अधिकं भवति पुनः पुनः भवति plenty or repetitive that's the meaning of yang pratyaya and dhatus so tatha pa dhatoh yang pratyaya krite pepiya dhatu siddhau punah tatra आत्मनेपदत्वात् पुनः तत्र शानच् कृते पेपीयमान शब्दसिद्धिः भवति तस्मात् नपुंसकलिङ्ग एकवचने पेपीयमानम् इति अर्थः भवति पुनः अत्र कर्मणि अर्थे भवति अत्र पुनः पुनः पीयते इति पेपीयमानम् इति अर्थः सो one which is repeatedly
drunk. It is called पेपीयमानम्. केन अथवा कैः पुनः पुनः पीयते. किं पीयते? भारतपङ्कजमेव. सो पुनः पुनः पठ्यते, पुनः पुनः पङ्कजात् उपदेशाः स्वीक्रियन्ते इति अर्थः. सो तर्हि कैः तत् क्रियते? सज्जनषट्पदैः तत् क्रियते. तत्र सज्जनः गुड पीपल. सज्जनः एव षट्पदः. षट्पद इत्यस्य अर्थः मधुमक्षिका इति अर्थः भवति. One which takes the honey and goes, that honey bee is actually called षट्पद. But in general, anything which has 6 legs is षट्पद. But here in this context, it is madhumakshika. So sajjanaः एव षट्पदाः भवन्ति. So they are the madhumakshikas. And षट्पदैः तैः पुनः पुनः पीयमानमस्ति भारतपङ्कजम् इति अर्थः. सो कथं ते पिबन्ति? मुदा पिबन्ति. मुद् नाम आनन्दः. अत्र स्त्रीलिङ्गशब्दः. पुनः तस्य तृतीया एकवचने मुदा इति भवति. आनन्देन ते सज्जनाः भारतपङ्कजं पिबन्ति इति अर्थः. पुनः कुत्र? लोके, अस्मिन् लोके इति अर्थः. तत्र सरलार्थः. पुनः कथं कदा पिबन्ति? अहरहः. अहः नाम दिनम्. अहः अहः इति दिनं दिनं, प्रतिदिनं, सर्वदा इति अर्थः. सर्वदा सज्जनाः मधुमक्षिकारूपेण भारतपङ्कजे विद्यमानान् विषयान् पुनः पुनः स्वीकुर्वन्ति आनन्देन अस्मिन् लोके इति अर्थः. अत्र आहरहः शब्दस्य रूपसिद्धिं वयं लघुसिद्धान्तकौमुदी कक्षायां वयं दृष्टवन्तः. यदि केऽपि तत्र इच्छन्ति अथवा जानन्ति तत् गणे प्रेषयितुं शक्नुवन्ति आहरः शब्दस्य रूपसिद्धिम्. इदानीं कलिमल प्रध्वंसी इति विवरणं ददामि वा महोदय? वदतु. अत्र कलिमल विग्रहद्वयं भवति. कलेः मलं कलिमलम् अथवा कलिः एव मलं कलिमलं तथापि भवति. अतः कलिमल शब्दः सिद्ध्यति. पुनः कलिमलस्य प्रध्वंसनं करोति एतद् इति कलिमलप्रध्वंसी इति निन् प्रत्ययः भवति. तत्र निन् प्रत्ययः भवति. अमृतवर्षिणी तद्वयं दृष्टवन्तः प्रथमश्लोके. तथा अस्तु महोदय. तथा अत्र नपुंसकलिङ्गे प्रध्वंसी इति कृदन्तरूपं भवति. कलिमलस्य प्रध्वंसनं करोति एतद् इति कलिमलप्रध्वंसी इति नपुंसकलिङ्गे रूपम्. महोदय अत्र आहरः इति दिने दिने इति अर्थं भवति वा? दिनं दिनम् इति आहरः. दिनं दिन प्रतिदिनम् इति. अहं दिनं दिनं श्लोकं पठामि तथा वक्तुं शक्नुमः. अथवा वीप्सार्थे प्रतिप्रयोगे अपि अहं प्रतिदिनं श्लोकं पठामि तथापि वक्तुं शक्नुमः. So in short, let the Bharata Pankajam be for our goodness. And what is that Bharata Pankajam? It is the Vakyams of Parasharya Muni, that is Vyasa. And it is the Sarojam, it's a flower, Padma flower. And it's Amalam, which it is pure in form, it doesn't have any impurities. And it has more flavor of the Gita Artha. And it has many stories inside in the form of filaments. And it has Harikatha and Upadeshas, and because of which it is actually expressed in this form. And this is continuously taken or consumed by good people in the form of Madhumakshikas, Pratidinam and Anandena in this loka. And finally, it does the Kalimala Pradvamsanam. So that's the overall meaning. So Punaha Shlokaha. Parasharya Vacha Sarojamamalam Geetartha Gandodgatam Nanakyanaka Kesaram Harikatha Sambodhana Bodhitam Loke Sajjana Shatpadairaharaha Pepiyamanam Muda Bhuyat Bharata Pankajam Kalimala
प्रध्वंसि न श्रेयसे. Astu. Thank you all for watching this video online. If there are any questions or clarifications, you can post them on the comment section below. And if you are interested to join the live sessions and if you meet the prerequisites of the course, you can register for the course from the link in the description. If you like this video, please like and share this video with others. And dhanyavadaha. Vayam punaha milishyamah.